शिवाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरस्यान्तरं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके गम्याप्येकं परायणं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जन्ममुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगद्गुरुं देवदेव अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तदेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्यस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवनेजं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभगवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमोऽतः यद्भक्त्या पुण्डरीकाक्षः सवैरक्षेत सदा परमं यो महातेजः परमं यो महातपः परमं यो महाब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां देवव्ययः यत् सर्वाणि भूतानि भवत्यादियुगागमे यस्मिन् च प्रलयो याति पुनरेव लोकक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रमे शृणुयामभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णुनाम सहस्रस्य वेदव्यासो महाऋषिः छन्दो मधुस्तप्तकाले भगवान् देवैः अमृतं सुलभो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं